गट्टिगा महावं लंबोदराय महा ओम विकटाय महावं घनाय महावं गणाध्यक्षाय महावं धूमकेतुवे महावं गणाधिपाय महावं कुटुंबाय महावं शोषपकरणाय महा ओम हिरण्यमय महावं स्कंदपर्वजाय महावं सर्वसिद्धिप्रदायकाय महावं ओम श्री कुमार गुरवे नमः नानाविध परिमलपत्र पुष्पाक्षतान् समर्पयामि धूपं वनस्पतिर्भवैर्दिव्यैर् नानागन्धैः समेतमाग्रेण सर्वदेवानां धूपोऽयं मृदों प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणाय स्वाहा मध्ये अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः शुद्धाचमनीयो समर्पयामि जगन्नकहालम्बोदरस्सुगुणविद्याराजोगनादिपादमकेतुर्गणाध्यक्षपालयन् लोकजानः हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यप्पडेत् विद्यारम्भे वाहे च प्रवेशे निर्गमे तथा सङ्गामे सर्वकार्ये च विद्यस्तस्य न जायते श्रीमहागणाधिपतये नमः वेदोक्तसुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि वक्रतुण्ड महाकाय कोटि सूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा इति प्रार्थनापूर्वक नमस्कारान् समर्पयामि समस्य सूर्यस्य सर्वलिङ्गक्षस्थापितिवानि मन्त्रं पवित्रं देवदाय मङ्गलं दक्षिणाङ्गोत्राय नमः जगन्नाथं लोकानुग्रहकारणं मेघं ब्रह्मन्दे शिवाय नमो नमः ओम श्री महाैतमुत्रमृतनागणवैव सुनानाभयङ्कराभिनश्रीराघोरयस्तचलानश्रीदेवदेः ओम नमो भगवते ओम दक्षिणाङ्गोत्राय नमः ओम नमः शिवाय शिवतमाशिवं बभूवते नमः घोरा पापघासनेति ज्ञानस्तनवासिन्दमजाकिरिसिन्दापिचाकशेः यामिशङ्किरिसिन्दास्ते प्रशस्तवे शिवाङ्किरित्रताङ्कुरमाहिकोशेः पुरुषं जगतो शिवेन उच्चसात्पाकिरिसाच्च यथा न सर्वं जगत यक्ष्मको समनासतो अध्यबोधते वक्तः प्रथमो दैव्याभिषको हि कुत्सर्वाण्यं भयन्तर्वाश्च गातदान्यासो यस्ताम्रोर्णोतमभृत्समङ्गलः अविदो दीक्षस्य दासास्तुतो वै शागो जडयमः असय्यावसर्पतनीलग्रीवाविलोहितः उतैनं गोपादशुन्नतहार्यः उतैनं विश्वाभूतानि चतुष्टामणयाद्रा नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे
प्रमुञ्चन्मनस्तमोभयोरात्मयोज्याम्यास्तदेहस्तैशवपरादापगवोपापतत्यनुस्पकं सहस्राक्षसदेशदेन चेरिसुल्यानम्मुखासिभोनस्वनाभवाविद्यन्द्रः कपर्तिनाभिसल्योपाने सन्नस्य च वापरस्न याते हेद्रमेष्टमहस्ते बभूवते द्रमहतयास्मान् विस्मतस्त्वम यक्ष्मे परिभुजा नमस्ते अस्त्वायुधायाना तथा दृष्टमे उपाभ्यामते नमो बाहुभ्यां तन्मने परिते तन्मनो अथो जयशदिस्तवारे अस्मन्निदेहिनो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महा नमो हिरण्यवाहवेशे नान्यदिशाञ्जपतगे नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतगे नमो नमः सस्मिञ्जरायत्रिसीमदेवतीनां पतगे नमो नमः बभ्रुषाय व्यव्याधनानां पतगे नमो नमः हरिकेशाय पवित्रे पुष्टानां पतगे नमो नमः जगतां पतगे नमो नमः रुद्राय तथा विनयक्षेत्राणां पतगे नमो नमः सूताय हन्त्यायवनानां पतगे नमो नमः रोहिताय स्तपतगे वृक्षाणां पतगे नमो नमः मन्त्रिणे वाणिजाय दक्षाणां पतगे नमो नमः भवन्तगे वारवस्कृताय औषधीनाम् उच्चैर्घोषाय कन्दयते पत्तीनां पतगे नमो नमः कृष्णमीताय धावते सुप्नां पतगे नमः नमः सहमानाय व्याधिनीनां पतगे नमो नमः ककुबायिनि संगिने पतगे नमो नमो शङ्गिने शतमते तस्कराणां पतगे नमो नमो वञ्चते परञ्चते स्थायुनां पतगे नमो नमो चेरवे परतरायारण्यानां पतगे नमो नमः सृगावेभ्यो जिगागो सत्यां सुतां पतगे नमो नमो श्रीमद्भ्यो पतगे नमो नमो श्रीशने गिरित्राय कुलञ्जानां पतगे नमो नमः ईशमद्योतन्माविभ्यश्च मो नमो नमः तन्मानेभ्यः प्रतिददानेभ्यश्च मो नमो नमः आयच्छद्योभ्यश्च मो नमो नमः अस्यद्यो विद्युद्भ्यश्च मो नमो नमः आसीनेभ्यश्च गानेभ्यश्च मो नमो नमः जाग्रद्भ्यश्च मो नमो नमः तिष्ठद्यो धावद्भ्यश्च मो नमो नमः सभाभ्यश्च सभापतिभ्यश्च मो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च मो नमः नमः व्याधिनीभ्यो विद्यन्तेभ्यश्च मो नमो नमः उगनाभ्यश्च गुणहदेभ्यश्च मो नमो नमः गुच्छेभ्यो गुच्छपतिभ्यश्च मो नमो नमः व्रतेभ्यो व्रातपतिभ्यश्च मो नमो नमः गणेभ्यो गणपतिभ्यश्च मो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च मो नमो नमः महद्भ्याक्षुल्लकेभ्यश्च मो नमो नमः हृदिभ्यो हृदेभ्यश्च मो नमो नमः हृदेभ्यो हृदपतिभ्यश्च मो नमो नमः सेनानिभ्यश्च मो नमो नमः क्षत्रुभ्यः संग्रहीतुभ्यश्च मो नमो नमस्तक्षभ्यो अर्धकारेभ्यश्च मो नमो नमः कुलालेभ्यः कन्मालेभ्यश्च मो नमो नमः पुण्यष्टेभ्यो निषादेभ्यश्च मो नमो नमः धन्वगुभ्यश्च मो नमो नमः वरगुभ्यश्च वनिभ्यश्च मो नमो नमः स्वभ्यश्वपतिभ्यश्च मो नमः विश्वतस्वामवृष्टियम्बभावादित्य संघते इति क्षीरेण आस्नपजामि सद्यो जातं प्रवत्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्मवान् भवोद्भवाय नमः इति क्षीरस्नानं समर्पयामि तदिक्रावरणकारचं जिष्णोरस्वस्य वाजनः सुरभिनमुखाकरत्प्रणः योगोषधारसुतो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रमदनाय नमः सर्वभूतदोनाय नमः मनोन्मनाय नमः इति दधिस्नानं समर्पयामि यते मधुक्षरन्ति सिन्धवः माध्वेन्नस्तन्दोषदेहे मधुनक्तमतोषधि मधुमत्पार्थिवगोरजः मधुद्योरस्तुनः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वेर्गावो भवन्तु इति मधुस्नानं समर्पयामि ॐ स्वामी तु नाम्ने स्वादुरमित्राय वरुणाय वायवे बृहस्पतये मधुमाकुम्वताभ्यः श्रीबालब्रह्मेश्वरस्वामिने नमः चक्रस्नानं समर्पयामि या पिङ्गलाय नमः ॐ कृत्तिकासुतवे नमः ॐ निधनपतये नमः ॐ निधनपदान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ बबाय नमः ॐ बबलिङ्गाय नमः ॐ शर्वाय नमः ॐ शर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ सुबलाय नमः ॐ सुबललिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः परमलिङ्गाय नमः ॐ श्री पार्वती समेत बालब्रह्मेश्वरस्वामिने नमः नानाविधपरिमलपत्रपुष्पाक्षतान् समर्पयामि धूपम् ॐ धूपं वनस्पत्योर्भवैर्दिव्यैर्नानागन्धैः समेतवाक्रेण सर्वदेवानां धूपोऽयं प्रदोष्यतान् धूपमाग्रापयामि सात्यं त्रिवर्तसंयुक्तं मन्येन योजितं वैगुंग्रहाणमङ्गलं देवं त्रैलोक्यं देवरापावत्यादिवं प्रैत्यामि देवाय परमात्मने धूपदीपानानन्तरमुखे शुद्धान्नोपयामि नैवेद्यं ॐ भोर्भुवस्वः तत्सवितृवरेण्यो भर्गो देवस्य धीमहि योजनः प्रचोदयात् सत्यन्वर्तेन परिञ्चयामि अमृतोऽस्तु प्रातःकालमेश्वरे पार्वती समेत बालब्रह्मेश्वरस्वामिने नमः तात्कालिकनादिकेलबलान् निवेदयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणाय स्वाहा मध्ये मध्ये योगपाणियो समर्पयामि अमृताभिधानमसि उत्तरापोषणं समर्पयामि हस्तः वृक्षालयामि पादः वृक्षालयामि मुखे शुद्धः आचमनीयो समर्पयामि पूगीफलैश्च कर्पूरेणागफलेन मुक्ता समायुक्तो ताम्बूलं प्रदोक्यतान् ताम्बूलं समर्पयामि घोरघोरद्रेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः
शुद्धाचमनीयो समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव शम्भों शङ्कर हर तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्री बालब्रह्मेश्वरस्वामिने नमः वेदोक्तसमन्नदिव्या मन्त्रविश्वाञ्जलिं समर्पयामि ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्ता शिवो श्री बालब्रह्मेश्वरस्वामिने नमः आत्मप्रदक्षिण नमस्कारान् समर्पयामि भवाय देवाय नमः सर्वाय देवाय नमः सर्वस्य देवस्य नमः प्रसवश्च मे प्रगतिश्च मे प्रसदिश्च मे दीदिश्च मे कृतश्च मे चित्तञ्च मे आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे ओजश्च मे सहश्च मे आयुश्च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगोषु च मे शरीराणि च मे जिगेष्ठ्यं च मे आधिपत्यं च मे मन्युश्च मे भातिमा च मे वस्मा च मे त्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्वजश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपदं च मर्धं च मर्धिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे शस्य मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे सूच्च मे धीरं च मे लगच्च मर्तं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शीलं च मे सुषा च मे सुदिनं च मे स्वसमेतु ते विश्वदस्सोमवृष्णियं भवावाजस्य सङ्गधे दधिक्रावन्नोकारशन् विष्णोर्श्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगं शितारिषतु दध्नास्नपयामि मूर्ति देवता अनुग्रह प्रसाद सिद्ध्यर्थं सकल आतंक निवृत्त्यर्थं दक्षिणामूर्ति देवता पूजाञ्च करिष्ये यज्ञोपवीतं बलमस्तुतेजः मरण अक्षत्रवेणुपतिगा अक्षतं समर्पयामि गन्धद्वारान्तुरा 100 సార్లు వేయాలి అందుకని నిదానంగా వేస్తున్నాండి ఓం దక్షిణామూర్తయే నమః అంటూ వేయండి నాన్న ఓం దక్షిణామూర్తయే నమః ఓం అంటూ వేయండి आज्ञाने नमः ओम नायने नमः ओम गद्वेभिन्ये नमः ओम भूतनात् पुरातनायने नमः ओम उक्षवाहनायने नमः ओम चर्मवासिन्ये नमः ओम पीताम्बरविभूतये नमः ओम विद्यादायिने नमः ओम शुक्लतनयायने नमः ओम विद्यादायिन्ये नमः ओम गणाधिपायने नमः ओम प्रणवद्रुतासम् माताये नमः ओम प्रियमूर्तये नमः ओम परब्रह्मणे नमः ओम नागत्यायने नमः ओम शान्तरूपायने नमः ओम सर्वलोकविभूषणायने नमः ओम अर्धनारीश्वरायने नमः ओम देवायने नमः ओम मुनिसेव्ये नमः ओम सुरोत्तमायने नमः ओम व्यक्तनादेवायने नमः ओम भगवते नमः ओम देवी चंद्राग्निलोचनायने नमः ओम जगद्गुरवे नमः ओम महादेवायने नमः ओम महानंदायने नमः ओम परायणे नमः ओम जलधरायणे नमः ओम महायोगिने नमः ओम ज्ञानमालांकुपायने नमः ओम
व्यामाङ्गजवस्तायिन्ये नमः ॐ विशुद्धये नमः ॐ यादायिने नमः श्री दक्षिणामूर्तिदेवताभ्यो नमः नाना कोपट्टिपट्టు చేసేయండి స్వామికి ఓం ఇట్లా హతగా రెండు చేతులు प्राणाय स्वाहा अपानाय स्वाहा ओम ज्ञानाय स्वाहा स्वाहा ध्यानाय स्वाहा समानाय स्वाहा सर्वे एभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः रियाचनो गृहे लक्ष्मीराष्ट्रस्य या मुखे तया मासगो सृजामसि देवशम्भों शङ्कर हर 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 ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यं ॐ तत्पुराणमः अन्तर्भूतेषु मद्दं मद्वत्वमिन्द्रत्वदन्तरापो ज्योतिरसो अमृतं ब्रह्मवोद्भवस्सर्वो ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणाधिपतिर्ब्रह्मा शिवो मे सदाशिवो सुवर्ण दिव्यमन्त्रपुष्पं अर्पयामि अक्षतवेति नमस्कारं त्राहि मां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर वरिष्ठान्ते रसदुषि गणै रावृतै ब्रह्म निष्ठै आचार्येन्द्रं करकलित चिन्मुद्रा मानंद मूर्तिं स्मात्मा रामं समीपे भूमिभागे निषन्नं सकल मुनि जनानां ज्ञानदातार मारात् त्रिभुवन गुरुमीशं दक्षिणामूर्ति देवं నమస్కారం చేసుకోండి అహర్నిశం మయా దాసోయం ఇతి మాం మత్వా క్షమస్వ పరమేశ్వర. అందరూ కూడా మోకాళ్ళ మీద కూర్చొని మనస్ఫూర్తిగా నమస్కారం చేసుకోండి. స్వామి మీరు చేయకూడదు, ఆడపిల్లలు మోకాళ్ళ మీద ఉంది నమస్కారం చేయాలి. మోకాళ్ళ మీద అట్లా అవును समानाय स्वाहा स्वाहा ओम ह्रीं ह्रीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा स्वाहा ओम ह्रीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा स्वाहा ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा स्वाहा ओम ह्रीं क्लीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा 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 ओम ह्रीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा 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 ओम ह्रीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा स्वाहा ओम ह्रीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा स्वाहा ओम ह्रीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा ओम ह्रीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा स्वाहा ओम ह्रीं क्लीं ग्लौं गणपतये वरदोषोजनमे समानाय स्वाहा स्वाहा ओम ह्रीं क्लीं ग्लौं गणपतये ओम मणितत्वात्मने श्री लक्ष्मी गणपति देवतायै नमः नैवेद्यं परिकल्पयामि नमः स्वाहा लक्ष्मी गणपतये नमः शंगति स्वाहा
नमस्ते स्वायुधायाना तथाय विष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्मने स्वाहा नमो हिरण्यभावे सेनान्ये दिशान्यपदये नमः स्वाहा नमस्तस्मिञ्जराय त्रिषेमते पथीनां पदये नमः स्वाहा नमो हरिकेशायोपवीतने विष्टानां पदये नमः स्वाहा नमो रुद्राय ददाविने क्षेत्राणां पदये नमः स्वाहा नमो रोहिताय स्तपतये वृक्षाणां पदये नमः स्वाहा नमो भवन्तये वारिवस्कृताय औषधीनां पदये नमः स्वाहा नमः कृत्स्नवेदाय धावते तत्त्वनां पदये नमः स्वाहा नमः ककुभायरहङ्गिने स्तेनानां पदये नमः स्वाहा नमो वञ्जते परिवञ्जते स्थायूनां पदये नमः स्वाहा नमः सृगाविभ्यो जिघागोसद्भ्यो मिश्रतां पदये नमः स्वाहा नमः विश्लेषणे गिरिचराय कुलुञ्जानां पदये नमः स्वाहा नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमः स्वाहा नमो अस्यद्भ्यो विद्युद्भ्यश्च वो नमः स्वाहा नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमः स्वाहा नमः सभाभ्यः सभापतिभ्यश्च वो नमः स्वाहा नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमः स्वाहा नमः कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमः स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वो नमः स्वाहा नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथपतिभ्यश्च वो नमः स्वाहा नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमः स्वाहा नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः स्वाहा नमः जगद्भ्यो धन्वकृद्भ्यश्च वो नमः स्वाहा सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयोनिरापृणस्वा घृतेन पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति स्म पूर्णाहुतिमुहूर्तशुभमुहूर्तो अस्तु मेधारा सति दिवा येषा होयते कृतस्य वा येन मेषा धारामस्मिन् लोके बिन्वमानोपतिष्ठताज्येन ज्योतितेजो वा तेजो वरुन्धे तो कामावेव सोद्धारा कामानि वा वृन्धिं कामेत प्राणास्यान्नाद्यं वे समज समुपनदित कुतुक भर कुत गमन पवन वचन समधिगता परिगतमनाविति सरवस विरचित हरिविति हरिहत हरिपति धरि मुख सुरपति परिवृत निज निकट तटस्या पटवपटः वीणा वेनो तनुदिमित तद्धिमित दिमिततां दिक्तां दिक्तां दाहत तद्धिनो दकृतदिकृतदिकृतदों ताहत तलङ्कुदरगुडनुत्तध्वनिजनि सरिगमपदनि सद्वनिगानादिपन्ध्यमनुजातिपक्रतनुजा विवाह परजातमोहताशा सजास्तदा युदीया दिव्यमङ्गलयात्रा समुत्साहस्य भगवतः अन्नपूर्णा विशालाक्षी समेत श्रीकाशी विश्वेश्वरस्य कृपया पुरोधिन्मुखाच्युतोत्तिरिवा सहस्रघटनासुरोचितमहस्सुरो रुहाभा प्रलोहितकुलिप्रोह दक्षसरोधिपतदरुत्तमामृता करोपराजित करोपमर्दन विरोधि मृदुदास्वादितलसस्सजम्बयोगी सदा नदीयुतामुदा संवृता दुदार भक्ति प्रतात नगरा
శతమేనమేవ శివాత్మానం భవతి శరవరంగం భవతి శతమైశ్వర్యం భవతి శ్రీ పార్వతీ సమేతమాల బ్రహ్మేశ్వర స్వామక్య సత్యనారాయణావదేశ్య రుద్రమవజ్ఞాస సత్యనారాయణావదేశ్యాసుబ్రహ్మవజ్ఞాసహతపుత్రస్యాసబాంధవస్యాస క్షేమస్థైర్య ధైర్య విజయమయారాజకైర్యవర్ధసురే భవంతో బ్రువంతో యజమానస్య మనోవాంఛ్యా బలసిద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య వ్యాపారాభివృద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య సకల ఆటంక సిద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య పుత్రేం శీఘ్రమేవ కళ్యాణ ప్రసాద సిద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య పుత్రాయ పుత్రేం సకల కుజ దోష సర్పదోష సకల దోష నివారణ సిద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య పూర్వజన్మ ఇహ జన్మ పాప వినాశ సిద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య గృహే సకల తాంత్రిక బాధా శాకినే ఢాకినే బ్రహ్మ రాక్షస కిన్నెరకిన్ పురుషాలే గ్రహపీడానిష్ట దోష నివృత్తిరస్తు భవంతో బ్రువంతో యజమానస్య గృహే లక్ష్మీ స్థిర నివాస సిద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య సకల నవగ్రహ దోష పరిహార సిద్ధిరస్తు భవంతో బ్రువంతో యజమానస్య సకల నక్షత్ర దోష పరిహార సిద్ధిరస్తు భవంతో బ్రువంతో సమస్త సన్మంగళాని భవంతు సర్వం పరమేశ్వరార్పణమస్తు సర్వే జనాం సుఖినో భవంతు శతమానం భవతి శతాయుః పురుషः శతేంద్రియ ఆయుష్యేంద్రియే ప్రచతే